द्वितीरपञ्चकानां पञ्चमोत्सारः पञ्चत्रिंशतिखण्डः ॐ प्रभोदेवादाग्नज इत्यनष्टपः प्रथमे पदे विहरति तस्मात् स्त्रियोरो विहरति समस्यत्युत्तरे पदे तस्मात् पुमानूरो समस्यति तन्मथनं मथनमेव तदुःखमुखे करोति प्रजाते प्रजातते प्रददापशुभर्य एवं वेरप्रभोदेवादाग्नज इत्येवानष्टपः प्रथमे पदे विहरति वज्रमेव तत्परो वरीरामृतं करोति समस्यत्येवोत्तरे पदे आरम्भणतो वेवज्रस्यानिमासो दण्डस्यासो वरशोर्वज्रमेव तत्परहरतिक्विशते प्रातर्जातिपथञ्जोऽस्य स्तर्तस्तस्मै स्तर्तवे तृतीयपञ्चिकानां द्वितीयोत्थादः षोडशखण्डः इन्द्रं वे वृत्रञ्जघ्निवां सन्नास्तृतेति मन्यमाना सर्वा देवता अजुहस्तं मरुत एव स्वापजो नाजुः प्राणा वै मरुत स्वापजः प्राणा वै मरुत हैवैनस्पन्दन्नाजुहस्तस्मादेशोच्चतस्वाभिमान् मृगाधस्यस्तत आस्वापये स्वापि विहरित्यपहजज्ञैन्द्र मे बात ऊर्ध्वञ्छन्दस्य ते दुःख सर्वं मरुत्पदेदं भवत्य तेजस्कृतस्वाभिमान् मृगाधस्यस्तत आस्वापये स्वापि विहरति ब्राह्म